दामोदराय नमः। ॐ सङ्कर्षणाय नमः। ॐ वासुदेवाय नमः। ॐ प्रद्युम्नाय नमः। ॐ रजनाय नमः। अच्युताय नमः। जनार्दनाय नमः। उपेन्द्राय नमः। हरये नमः। ॐ श्रीकृष्णाय नमः। ॐ मत्स्याय नमः। ॐ कूर्माय नमः। वराहाय नमः। नारसिंहाय नमः। ॐ भार्गवाय नमः। ॐ रामाय नमः। ॐ बुद्धाय नमः। ॐ कल्किने नमः। ॐ नमः। नानाविधपरिमళ।